नमो नमः। वयं पवई नगरे विद्यमाने अय्यप्पा विष्णुमन्दिरे स्मः। केरला कैलेण्डर् अनुसारेण कर्कटकमासः तस्य अद्य अन्तिमः दिवसः। अयं मासः रामायणमासः इत्यपि जनाः वदन्ति। अस्मिन् मासे भगवती सेवा इति प्रमुखः कार्यक्रमः भवति। अयं कार्यक्रमः सम्पूर्णमासं यावत् भवति। तस्य समापनम् अन्तिमे दिवसे 31 दिनाङ्के कर्कटकमासस्य भवति। तद्दिवसे महाभगवती सेवा भवति। सम्पूर्णं मासं यावत् अस्य मन्दिरस्य प्रमुख अर्चकः श्री विष्णु नम्बूतिरि इत्यस्य मार्गदर्शनेन सर्वेपि भक्ताः अत्र उत्साहेन भागं गृहीत्वा ललितासहस्रनाम्नः पारायणम् अपि च देवीमाहात्म्यस्य पारायणं प्रतिदिनं कृतवन्तः। साधारणं 1200 भक्ताः अत्र सोत्साहं भागं गृहीतवन्तः। तेषु बहवः अस्माकं पवई इत्यस्मिन् प्रवर्तमाने उपक्रमे संलग्नाः सन्ति। सः उपक्रमः नाम सहस्रमुखेषु संस्कृतम्। एते भक्तजनाः संस्कृतभाषायाः अध्ययनं च कुर्वन्ति, संस्कृतेन सम्भाषणं च कुर्वन्ति। धन्यवादाः। सदा कृष्टा करुणादित्यपालना दक्षिणा दक्षिणायाख्या कौलिनी देवता नृत्या कैवल्यवरदायिनी प्रिया सुधिमती सुधिसंस्कृतवैभव मनस्थिति मानवती महेशी मङ्गलावली विश्वमाधारयत्राक्षी विशालाक्षी निरालिनी परमोदाया परामोदामयोन्मयी योगेशी विमानस्तावश्री वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाभिचायिनी पञ्चमी पञ्चभूतेशी पञ्चसंख्योपदायिनी शाश्वती शाश्वतैश्वर्या धर्मदा सम्पूर्णोहिनी धराधरसुधाधन्या धर्मयी धर्मवद्धिनी योगावीरा गुणावीरा सर्वावीरा समर्थिका बन्धुकुसुमप्रज्ञा बालावीरा विनोदिनी सुमङ्गली सुमगली सुरेशाढ्या सुवासिनी सुवासिन्यर्चनप्रीता शोभना सिद्धमानसा इन्दुरप्रणवन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीशिवङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिगण्डेशी करुणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासाभिषयज्ञाता षडङ्गादीकरूपिणी अव्याजकरुणामूर्तिरज्ञानां ध्वंसदीपिका आबालकोपविदा सर्वानुल्यज्ञशासन श्रीचक्रराजविजया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवचैतन्यरूपिणी ललिताम्बिका श्रीशिवा शिवचैतन्यरूपिणी ललिताम्बिका श्रीशिवा शिवचैतन्यरूपिणी ललिताम्बिका एवं श्रीललितां देव्यां नाम्नां सहस्रं दुर्गां देवीं शरणमहं प्रपद्ये दुर्गां देवीं शरणमहं प्रपद्ये दुर्गां देवीं शरणमहं प्रपद्ये श्रीललितापरमेश्वरी देवतां ॐ नमो देवी महादेवी शिवाय शततं नमः नमः प्रकृतिवज्राय नियताप्रणदास्मदं रौद्राय नमो नित्याय गौरे दात्रे नमो नमः योत्स्याय देवरूपिण्ये सुराय सदा
कल्याणे प्रणदाविद्ये सिद्धे गोत्रे नमो नमः नैरस्ये भूभृताङ्कृष्णे सर्वाण्ये नमो नमः रुद्राय रुद्रपायाय सायाय सर्वकारिणे ज्ञाते तदैव कृष्णाय धूम्राय सततं नमः हरिसौर्यादिरुद्राय नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठाय देवे नृत्ये नमो नमः या देवी सर्वभूतेषु विश्वमायेति संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्याधिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु यज्ञारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठाते भूतानामखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देवे नमो नमः क्षितिरूपेण या कृतस्वामिना संस्थिता जगत् नमस्तस्यै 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 नमो नमः सुधासुरेर्पूर्वाभीष्टसंप्रया तदा सुरेन्द्रेण दीनेषु देविता करोतु साना शुभहेतुमीश्वरि शुभानि भद्राणि विहन्तु जावत या साम्प्रतं चोददैत्यदाभिदे अस्मारवीशाच सुखे नमस्यते या च स्मृता दक्षिणमेव हन्ति न सर्वोपदो भक्तविनिर्नमूर्तिः दुर्गां देवीं शरणमहं प्रपद्ये दुर्गां देवीं शरणमहं प्रपद्ये दुर्गां देवीं शरणमहं प्रपद्ये ॐ ह्रीं योगिनि योगिनि योगेश्वरि योगवेङ्करि सर्वस्तावरेङ्गमस्य फलत्रयमोक्षमार्थे ॐ ह्रीं योगिनि योगिनि योगेश्वरि योगवेङ्करि सर्वस्तावरेङ्गमस्य फलत्रयमोक्षमार्थे ॐ ह्रीं योगिनि योगिनि योगेश्वरि योगवेङ्करि सर्वस्तावरेङ्गमस्य फलत्रयमोक्षमार्थे